सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्धं कुरु कुरुक्षेत्र वया गंगा प्रभास पुष्काणि चैतानि पुण्यतीर्थानि मम जलमांस जलयात्रा कर्म संकल्प काले भवन्तः गंगे महाभयं गंगा मातरं विष्णु हरि विष्णु हरि विष्णु शुक्लांबरधर विष्णु शशिवर्णं चतुर्भुजः प्रसन्नवदं ध्याये सर्वविघ्नपशान्तये स्मर्ते सकलकल्याणं भारजं तत्र जायते पुरुषोत्तमित्यमुद्रामि शरण हरि शङ्ख चक्र गदा पाणि द्वारिका महामुद्रा परिं कन्यां दर्शयते। ॐ गंगादेवी नमस्तानाय देवेभ्यो नमः। आसनं समर्पयामि। ॐ गंगादेवी सर्वचरणार्विघ्नजुगणे शतभूतं देवतानां चतः। ॐ गंगान्यः सर्वभूतानि देवतानायति सर्वभूते देवतुभ्यः दैवासाङ्गाकृतदेवानां धवलाङ्कुष्टं देवाय ते नमः। गंगादेवी सर्वचरणार्विघ्नजुगणे धूपं दीपार्थे दुर्वापत्रिगतपुष्पाणि षट्। ॐ जानिश्च जानित वेदः प्रतिमानो भयते देवाः गंगासाङ्कृतदेवानां मम जगमानाय सर्वकार्यसिद्धिप्रदो भवः प्रत्यानं भयते देवाः तत्त्वासं अयन्तरिक्षायतनत्वानं सर्वं कामार्थसिद्ध्याय गंगादेवी धूपं दीपार्थे दुर्वापत्रिगतं पुष्पाणि। अस्मामयते देवानाहभिषाः विधेम सज्जो समदृष्टं देवायते नमः। ॐ गंगाय नमः। गंगा आवाहयामि गंगामात्रा गच्छतः। ॐ गोदावरी नमः। गोदावरी आवाहयामि गोदावरी अत्र आगच्छतः। ॐ जमुनादेवी नमः। जमुनादेवी आवाहयामि जमुनादेवी अत्र आगच्छतः। ॐ कावेरी देवी नमः। कावेरी देवी आवाहयामि कावेरी देवी अत्र आगच्छतः। ॐ गोदावरी देवी नमः। गोदावरी देवी आवाहयामि गोदावरी देवी अत्र आगच्छतः। तत्त्वानं देवानां तत्र कल्पकल्पन्तिवेदन्तः जलश्रुति समुद्रत्वाः गंगादि नद्यां सरित समुद्राः तीर्थाभिषेके बहुर्तिजलेनः स्नाने समायते तमोससङ्गः। ॐ गंगाद्यां मयते देवानां प्रणेभ्यः वैश्वो भवति प्राणाभ्यो नमः। दैवासाङ्कृतदेवानां तत्र वेदे जगद्भूतानायते कल्पितेनभ्यः सस्वानं भयते देवानां तत्र वेदे जगद्भूत्वा अर्णाधामयते देवानाय यदिष्टं ते देवानायति सर्वं भूतानि देवतानां च तः चन्दनान्नादिग्रे सान्त्यते देवानां तत्कल्पितेनभ्यो नमः। ॐ श्रुध्याङ्गना देवानायते चतुर्धाङ्गाकृतदेवानायते कल्पितेनभ्यो नमः। ॐ सज्वानमयते देवानां कश्यपश्यं त्र्यायुषुः जमदग्नित्र्यायुषुं देवानां त्र्यायुषुं तन्मधेमदेमदस्थानं चन्द्रस्थानमयते देवाः कश्यपश्यं त्र्यायुषुः जमदग्नित्र्यायुषुं देवानां त्र्यायुषुं तन्मे अस्तु त्र्यायुषुं सत्यं स्थानायते देवानां तत्त्वाधाङ्कृतदेवानां च तः गन्धर्वाङ्कृतदेवानायते कल्पितेनभ्यो नमः। ॐ मत्स्याय नमः। ॐ कुर्माय नमः। ॐ मकराय नमः। ॐ सर्वदिवासजुगतस्य ब्रह्मदिवासजुगतस्य ॐ मण्डुकाय नमः। प्रत्यानवयते देवाञ्च ॐ सर्पाय नमः। सत्त्वनवतति देवानस्य मत्स्य जिळजवदन्तु जिषानं भयते देवाः सत्त्वं भूतानि देवानां खाद्यो नवस्थानायति गङ्गादिविषयङ्गवयते पवित्रः प्रतिनामयते देवानायते। ॐ मत्स्याभ्यो नमः। ॐ कुर्माय नमः। ॐ प्रतिभानयते नमः। ॐ दधस्थाभ्यो नमः। ॐ सर्पाय नमः। ॐ मण्डुकाय नमः। ॐ कुर्माय नमः। कुर्मे भवं भयते देवानायति सत्त्वभूतं देवतानां च कल्पितेनभ्यो नमः। ॐ सर्पाणां गृहीत्वा दत्त्वाहं देवतानो भवन्तनयति सर्वं भूतानि देवतानां च तः खाद्यजीवसमदृष्ट्वाहं जलजीवन्ति वासं च तः प्रस्थं भवति वासाय गङ्गामावासस्थले सर्वभूतं च देवतानां च तः गङ्गादिविश्य कल्पिति वास इति सज्जानं सत्त्वं भूतं च देवतानां च जलदात्रं कर्मेभ्यो नमः। पकजन्तु सत्त्वानां कृतदेवानायति कल्पितेभ्यः जनद्धां भजन्ति देवाः सत्त्वजानं समदृष्टाज्य। ଗୋଟେ କାମ କରେ ଆପଣ ଟିକେ ଯାଆନ୍ତୁ ରେଡ଼ି ଝିଅ ଦେଇଦେଲେ ଏଠି ବସିକିରି ଆହୁତି ଦେଇଦେବେ ଆଗ ପାଞ୍ଚ ଆହୁତି ଦିଅନ୍ତୁ ଇଏ ବସି ପଡ଼ୁନାହାନ୍ତି ହଁ ପାଞ୍ଚ ଆହୁତି ଦିଅନ୍ତୁ। ଓମ୍ ଗଙ୍ଗାୟ ଜଳ ସମର୍ପୟାମି। ॐ गोदावरी जल समर्पयामि। ॐ कावेरी जलं समर्पयामि। ॐ जमुनाय जलं समर्पयामि। जलसानामयते देवायते जलं समर्पयामि। ठीक है जा पूजा चत्वारि संघेयते मन्त्रस्यानां हिरण्यगर्भऋषिः अनुष्टुभछन्दः गङ्गादेवी देवताः मम आहुते विनियोगः। ॐ गङ्गाय स्वाहा। इदं गङ्गाय ॐ जमुनाय स्वाहा। इदं जमुनाय। ॐ गोदावरी देव्यै स्वाहा। इदं गोदावरी। ॐ कावेरी देव्यै स्वाहा। सार्जायते। ॐ घूर्णिसूर्याय नमो नमः। समर्पयामि। गीतं गङ्गादिवेशं धूपं समर्पयामि गङ्गादिवेशं दीपं समर्पयामि जलानां कृतदेवानं सर्वसन्ति समाज कृत्वा ज्ञानेन कृतदेवाञ्च वश्य भुवन्ति देवायते नमो नमः। चतुर्धे संगति मन्त्रसानयते देवानं सिन्दूरं ॐ सिन्दूरिव प्राग्धनेषु घनस्य वातः प्रचयन्ति जिह्वा घृतस्य धरः अरुषेण वाजी काष्ठभन्द्यानः पुण्यमानः आर्योमयते देवेभ्यो नमः। विश्वधायाङ्कुशस्य पृथिवीदशं पृथिवीदुयं पृथिव्यानां देवानां प्रतिमानायते देवेभ्यः अन्धासलोक्यो अधश्चैव।